अस्तु इदानीं वयं तावत् श्रुष्यामः शारदाम्बिका या साक्षात् मूर्तिमत्यः शारदाम्बिका भवन्ति इमे आचार्यः नन्दापुरी महोदयः अस्माभिः सह कदाचित् मिलितः आसन्नपि तत्रैव ए ऐ ओ सि मध्ये तत्परवर्तिनीपर्याये अपि अस्माभिः सह एव मिलितः आसन् कदाचित् पि एच् डि भाइवा मध्ये तो अस्माकम् उत्कण्ठा अस्तु इदानीम् अहम् अनुरुन्धे आचार्य स्वकीयं व्याख्यानं प्रस्थापयामि। नमो नमः। वागर्थाविव संप्रुप्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अस्य व्याख्यानमालायाः मान्याः हरेकृष्ण शतपथी महोदयः, मान्याः प्रमोद चंद्र मिश्र महोदयः, चडंगी महोदयः, अन्ये काव्यज्ञः रसज्ञश्च। ध्वनिभेद विमर्शः इत्ययं विषयः अद्य मम। एकनिमिषम्। ध्वनिभेद विमर्शः इति अद्यतन विषयः मम। आनन्दवर्धनेन प्रप्रथमं ध्वनिकाव्यस्य ध्वनेः व्यञ्जनायाः च, प्रथमं व्यञ्जनायाः अनन्तरं ध्वनिरूपेण कथं सा परिवर्तते इति ध्वनिप्रतिष्ठापकः आनन्दवर्धनः तस्य किञ्चित्, आनन्दवर्धनेन कथं ध्वनिप्रभेदाः कृताः तस्य विमर्शं कृत्वा अनन्तरम् अन्येषां कुर्मः इति मम मतिः। आनन्दवर्धनस्य कृते अभिनवगुप्तेन सरुदयचक्रवर्ती इति, सरुदयचक्रवर्ती खल्वयं ग्रन्थकृत् इति उक्तम् अभिनवगुप्तेन। आनन्दवर्धना कस्य न स्यात् आनन्दवर्धना इत्यपि राजशेखरेण उक्तं तत्र। एतस्य महत्वपूर्णम् अवदानं यत् आनन्दवर्धनात् पूर्वं ध्वनिरिति नामपि न श्रुतं कैः इति अभाववादिनः, भाक्तवादिनः येषां मतानि अत्र प्रस्तुतानि आनन्दवर्धनेन, तेन ज्ञायते आनन्दवर्धनात् पूर्वम् एतादृशं विवरणं काव्यस्य तत्त्वं, न केवलं काव्यस्य तत्त्वं, काव्यस्य आत्मा ध्वनि एतादृशं विवरणम् आनन्दवर्धनात् पूर्वं केनापि न कृतम् आसीत्। अत एव आनन्दवर्धनस्य अवदानं महत्वपूर्णम्। ध्वन्यालोके प्रथममेव काव्यस्य आत्मा ध्वनिरिति बुधैः इति उक्त्वा ध्वनेः प्रतिष्ठापन अनन्तरं तस्य विवरणं भेदाश्च आनन्दवर्धनेन उक्ताः तत्र। किं वदति सः प्रथमं? काव्यस्य आत्मा ध्वनिरिति बुधै यः समाम्नात् पूर्वः तस्याभावं जगदुरपरे भाक्तमाहुस्तमन्ये केचित् वक्षां स्थितमविषये तत्त्वमूचुस्तदीयं तेन ब्रूमः सहृदयमनः प्रीतये तत्स्वरूपम्। किमर्थम् एतत् स्वरूपं वक्तव्यं, कीदृशं तस्य स्वरूपं, के तस्य विरोधकः इति सर्वम् अस्यां प्रथम कारिकायां आनन्दवर्धनेन उक्तम्। ध्वनिशब्दस्य व्युत्पत्तिरपि तत्र दत्ता अस्ति। ध्वनिः नाम किं, कुतः आयातः अयं ध्वनिः? तर्हि वैयाकरणः प्रथम, अत्र वैयाकरणात् ध्वनिर्स्वीकृता इति आनन्दवर्धनेन स्पष्टीकृतं वर्तते। ध्वन्यते इति ध्वनिः, ध्वनति इति ध्वनिः, ध्वननम् इति ध्वनिः इति उक्त्वा, एकनिमिषस्य वाच्यार्थः व्यङ्ग्यार्थः ध्वननव्यापारश्च अत्र ध्वनिशब्देन उक्तः इति वदन्ति। प्रथमं विरोधकः बहवः आसन्,
तत्र अहं न गच्छामि पूर्णरूपेण यतोहि अद्यतन विषयः न अभाववादिनः केच भक्तवादिनः इत्यपि अत्र विस्तरेण न पश्यामः परं केवलं तस्य स्वरूपं कीदृशं ये अभाववादिनः आसन् तैः स्थानव्यतिरेकेण यत् किमपि काव्य अस्ति तत् हानिकारकं कमनीयकं यद्वर्तते तद् विना न किमपि अन्यत् तत्र भवति इति एतेषां अभाववादिनां मतम् केचन वदन्ति तत्र अलङ्कारादिषु ये धर्माः वृत्तिरीति इत्यादयः गुणवृत्तिरीति अलङ्कारः इत्यादिषु कुत्रचित् अन्तर्भावः भवितुम् अर्हति ध्वनेः तर्हि कस्यचित् अलङ्कारे अस्य अन्तर्भावः करणीयः न भिन्नत्वेन ध्वनेः ग्रहणं करणीयम् इति तेषां मतम् परम् आनन्दवर्धनेन आनन्दवर्धनस्य ध्वन्यालोकस्य वैशिष्ट्यमेव एतत् यत् तेन खण्डनपरसरं स्वमतप्रतिष्ठापना अत्र कृता ध्वनेः अत एव प्रतिष्ठापकरूपेण ध्वनिप्रतिष्ठापकरूपेण तस्य महत्वम् अतीवम् अनन्यसाधारणं तस्य महत्वम् भाक्तमाहुस्तमन्ये प्रथमकारिकायामेव तेन उक्तं भाक्तमाहुस्तमन्ये तर्हि भाक्तवादिनः किं वदन्ति ते वाक्यार्थात् भिन्नं व्यापार भिन्नार्थम् अनुमन्यते परं व्यङ्ग्यार्थं न अनुमन्यते अत एव तैः उक्तं लक्षणायां ध्वनेः अन्तर्भावः भवितुम् अर्हति अन्यार्थः वाच्यात् अन्यार्थः यदि लक्षार्थः तथैव अयमपि अर्थः यदि स्यात् तर्हि तस्य अन्तर्भावः लक्षणायां भवितुम् अर्हति परं तस्यापि खण्डनम् अभिनवगुप्तेन आनन्दवर्धनेन अत्र कृतम् केचन स्थालीनबुद्धयः इति उक्तम् अनिर्वचनीयवादिनाम् अनिर्वचनीयतावादिना वादिनः ये तेषां कृते आनन्दवर्धनेन स्थालीनबुद्धयः इति प्रयोगः कृतः ते जानन्ति तस्य स्वरूपमपि जानन्ति परं वक्तुं न प्रभवन्ति अतः तैः ध्वनिविषये किमपि नोक्तम् अतः शालीनबुद्धयः इति ध्वनिभेदः यत्र उक्तः आनन्दवर्धनेन तत्र तेन प्रथमं ध्वनिलक्षणं करणीयमासीत् यतोहि तस्मात् पूर्वं न केनापि एतादृशं विवरणं कृतं न चापि काव्यस्य आत्मतत्त्वरूपेण ध्वनेः विमर्शः इतः पूर्वं कृतः आसीत् अत एव लक्षणं प्रथमं करणीयं प्रथमोद्योते ध्वनिलक्षणं तेन कृतम् तत्र कारिका वर्तते यत्रार्थशब्दो वा तमर्थम् उपसर्जनीकृतस्वार्थौ व्यङ्क्तकाव्यविशेषः स ध्वनिरिति बुधैः कथितः अत्र अभिनवगुप्तस्यापि अवधानं महत्वपूर्णं वर्तते यतोहि तेन लोचनटीकायाम् अस्य स्पष्टीकरणं प्रतिष्ठापनं दृढं कृतम् लोचने अत एव तस्यापि ध्वनिसम्प्रदाये महत्वपूर्णम् अवधानं वर्तते अस्यां कारिकायां यथा वयं वदामः व्यवच्छेदकं लक्षणं तत्र भवति कस्यापि लक्षणं करणीयं चेत् तद् व्यवच्छेदकं लक्षणं भवतु तत् अन्यत्र कुत्रापि न गच्छेत् न तस्य अव्याप्तिः न वा अतिव्याप्तिर्भवेत् अत एव एतादृशं लक्षणम् अत्र आनन्दवर्धनेन कृतम् शब्दः अर्थो वा तेषां तयोः उपसर्जनीभूत अर्थः यदि काव्यविशेषः काव्यविशेषं तत्र व्यङ्क्तः तर्हि स ध्वनिः इति बुधैः कथितः कैश्चन तत्र व्यङ्क्त इति द्विवचनं किमर्थं प्रयुक्तम् आनन्दवर्धनेन तद्दुष्टम् इत्यपि उक्तम् भट्टनायकस्य मतम् अभिनवगुप्तेन अत्र प्रस्तुतम् सः वदति व्यङ्क्त इति द्विवचनं दुष्टम् इति केनचित् उक्तम् परं तन्नयोक्तम् न योग्यम् यतोहि शब्दस्य अर्थस्य च सहकारिता न त्रुट्यति कुत्रापि अत एव शब्दो वा अर्थो वा अत्र वा इति विकल्पार्थेन ग्राह्यः समन्वयात्मकं शब्दो वा अर्थो वा उभयम् अपेक्षते अत्र अत एव न तद्दुष्टमिति अभिनवगुप्तेन स्पष्टीकृतम् एतत्तु अभवत् ध्वनिलक्षणम् इदानीं ध्वनिलक्षणस्य विवरणात् अनन्तरं ध्वन्यालोकस्य महत्वपूर्णं कार्यं ध्वनि
प्रतिष्ठापनम् अतः यत्र यत्र अन्यानि विप्रतिपत्तयः सन्ति तेषां सर्वेषां खण्डनं कृत्वा आनन्दवर्धनः तत्र स्वमतं प्रतिष्ठापयति अत एव यत्र तेन ध्वनिभेदः उक्तः ध्वनिप्रकारः उक्तः सः प्रथममेव तेन प्रयुक्तं ध्वनिशब्दः प्रयुक्तः अनन्तरं प्रथममेव तेन एतादृशभेदः कृतः अतः अन्यैः अपि अनन्तरं मम्मटादयः ये सन्ति मम्मटादयः जगन्नाथ पंडित महोदय अथवा साहित्य दर्पणकार आनंदवर्धन से अनुकृतिरेव अनुसरणमेव कृतं सर्वैः केवलं कुत्रचित् मतभिन्नता वा ध्वनिभेदे कैश्चित् उक्तः तस्य किञ्चित् विवरणम् अद्य करणीयम् तर्हि प्रथमं आनन्दवर्धनेन कथं कृतं तस्य सविस्तरं किञ्चित् विवरणम् अहं करोमि प्रप्रथमं तेन प्रकारभेदद्वयम् उक्तं ध्वन्यालोके अविवक्षितवाच्यध्वनिः विवक्षितवाच्यध्वनिश्च तर्हि अविवक्षितवाच्यध्वनिः नाम लक्षणामूलध्वनिः भाक्तवादिनां मतम् आसीत् लक्षणायां तस्य अन्तर्भावः भवतु परं तत्र तेन खण्डनं कृतम् अतिव्याप्ततया अव्याप्ततया तद् भवितुं नार्हति परं ध्वनिः लक्षणाया लक्षणाध्वनेः भेदं भवितुम् अर्हति तादृशमत्र लक्षणामूल व्यञ्जन इत्यत्र अविवक्षितवाच्यध्वनिना तेन उक्ता अन्य प्रकारः विवक्षितान्यपरवाच्यध्वनिः विवक्षितान्यपरवाच्यध्वनेः ध्वनौ रसादीनाम् अन्तर्भावः भवति तर्हि कीदृशः अविवक्षितवाच्यध्वनिः तत्र तेन उदाहरणं दत्तं सुवर्णपुष्पां पृथ्वीं चिन्वन्ति पुरुषास्त्रयः शूरश्च कृतज्ञश्च यश्च जानाति सेवितुम् अत्र लक्षणामूलध्वनेः अथवा अविवक्षितवाच्यार्थः अत्र न विवक्षितः इति कृत्वा नाम तस्य त्यागः करणीयः अतः सः न विवक्षितः अस्मिन् श्लोके कथं भवति तत् सुवर्णपुष्पां पृथ्वीम् अत्र मुख्यार्थवादः पृथ्वी सुवर्णपुष्पां भवितुं नार्हति अथवा पुष्पाणि सुवर्णरूपाणि भवितुं नार्हन्ति अतः मुख्यार्थवादः तर्हि को अर्थः अत्र लक्षणया ग्राह्यः तर्हि लक्षणया सुवर्णपुष्पापदेन समृद्धिलक्ष्यते सुवर्णपुष्पां पृथ्वीं चिन्वन्ति अन्यत् पदम् अत्र वर्तते चिन्वन्ति चिन्वन्ति नाम अनायासेन ग्रहणम् अत्र अपेक्षते अत एव चिन्वन्ति पदस्य प्रयोगः अत्र कृतः अनन्तरं के चिन्वन्ति एतादृशां सुवर्णपुष्पां पृथ्वीं तर्हि शूरश्च कृतविद्यश्च यश्च जानाति सेवितुम् एते त्रयः अनायासेन समृद्धिम् आप्नुवन्ति इति लक्षणामूलध्वनिः अत्र अभिधामूलध्वनेः प्रकारः अनन्तरं तेन दर्शिताः इदानीम् अविवक्षितवाच्यध्वनेः प्रकारद्वयं तेन यत् कृतं तत् संक्षेपेण पश्यामः प्रकारद्वयं तत्र भवति छान्तरसंक्रमितम् अत्यन्तं तिरस्कृतं च भेदद्वयम् अविवक्षितवाच्यध्वनेः भेदद्वयम् आनन्दवर्धनेन अत्र प्रोक्तम् अर्थान्तरसंक्रमितध्वनिः लक्षणमूलध्वनिरेव अर्थान्तरसंक्रमितं वा भवतु अत्यन्ततिरस्कृतध्वनिर्वा भवतु अत्र उभयत्रापि लक्षणामूलध्वनित्वं तु वर्तते एव तस्य अर्थान्तरसंक्रमणध्वनि ध्वनौ उपादानलक्षणा भवति उपादानलक्षणया व्यङ्ग्यार्थः तत्र आगच्छति अतः लक्षणामूलध्वनिः अत्यन्ततिरस्कृतध्वनौ जहत्स्वार्था लक्षणलक्षणा वर्तते तस्य उदाहरणानि अत्र दत्तानि प्रप्रथमम् अर्थान्तरसंक्रमितध्वनेः भेदः यदा तेन उक्तः तत्र रामस्य उदाहरणं दत्तं वर्तते सर्वे जानन्ति प्रायः परं तथापि केवलं कथं तत् वर्णितं कथं तेन वर्णितम् इति द्रष्टुम् अयं श्लोकः अत्र वर्तते स्निग्धश्यामल
कांति लिप्तव्यतो विल्लत फलाका घना वाताशी करिण पयोद सुरुदाम आनंद केका कला कामम संतु दुर्लम कठोर हृदय रामोस्मि सर्वम सहे वैदेही तु कथम भविष्यति हा देवी धीरा भव। अत्र रामोस्मि सर्वम सहे इत्यत्र अर्थांतर संक्रमणम अयम अर्थः अत्र ग्राह्यः। परम अस्मिन् अर्थे अस्मिन् श्लोके न तादृशः अर्थः ग्राह्यः। किमर्थं न ग्राह्यः? यतो हि यद् वर्णनम् अत्र कृतं तत् सीता विरहेण यादृशी अवस्था रामस्य अभवत् तस्याः वर्णनम् अत्र कृतं। परम अत्र रामः वदति अहं तु सहे, परम देवी कथं सोढुं शक्नोति इति तस्य आशयः। तर्हि अत्र रामशब्दस्य केवलं दाशरथि रामः इत्यर्थः न अपेक्षितः। तर्हि कीदृशः रामः? येन दुःखं सोढुं तादृशः कठोरहृदयः। एकम् अत्र विशेषणमपि प्रयुक्तं तस्य कृते, कठोरहृदयो रामोऽस्मि सर्वं सहे। तर्हि तस्य कठोरहृदयत्वम् अत्र अपेक्षितम्। अत एव रामोऽस्मि सर्वं सहे इत्यत्र दाशरथि रामेण सह कठोरहृदया रामः अपि अत्र द्रष्टव्यः। तस्मिन् अर्थे रामोऽस्मि सर्वं सहे इति अत्र उक्तम्। अत एव अत्र उपादानलक्षणायां किं भवति? स्वार्थं तत्र यथा अत्र रामशब्दस्य दाशरथि रामः इत्यर्थः तु ग्राह्यः एव, परं तेन सह तस्य कठोरहृदयत्वम् अपि आवश्यकम्। अत एव अर्थस्य उपादानम् अत्र कृतम्। अत एव उपादानलक्षणा अत्र भवति, अजहल लक्षणा अत्र भवति, तेन व्यङ्ग्यार्थः अत्र। अत एव लक्षणामूलध्वनिः अर्थान्तरसङ्क्रमितध्वनिः इति अत्र वक्तुं शक्यते। अन्यदुदाहरणं तेन अत्यन्ततिरस्कृतवाच्यध्वनेः दत्तम्। रामायणस्य उदाहरणम् एतत्, रविसंक्रांत सौभाग्यस्तुषारावृत्तमण्डलः निश्वासान्ध इवादर्श चन्द्रमान प्रकाशते। अत्र किमर्थं रामायणस्य उदाहरणं दत्तम्? तर्हि आनन्दवर्धनस्य मतं ध्वनितत्वस्य विवरणं यद् अहं करोमि तद् न केवलं लक्षणग्रन्थे अपि तु लक्ष्यग्रन्थे अपि ध्वनिः अस्त्येव इति दर्शयितुम् आद्यकाव्यं रामायणं तत्रापि एतादृशं ध्वनितत्वं वर्तते इति दर्शयितुं तेन रामायणस्य श्लोकः अत्र स्वीकृतः। नमस्कार सर। हरे कृष्ण शतपथी महोदयः, नमो नमः। अहं विश्ववैष्णवसम्मेलने तत्र भवती अद्य आगत्य भवतु, सुकरः सर्वं कुशलम्? आमां कुशलम्, आनन्दम् अनुभवामि भवान् दृष्ट्वा। नन्दापुरी भवत्याः भवतु प्रचलतु, स्वरः किञ्चित् स्वरः न श्रूयते। से कोहन तो आपने लास्ट में चिबे के कोई दे पदे उन्हें कोई दे पदे तत्र भाषणम उपस्थापयतु अस्माकं सर्वेषां पक्षतः भवति रतम सुस्वागतम अस्माकं। धन्यवादः महोदय। ते सर्वे जानन्तु अस्माकं मैडम महोदय कविकुलस्य कालिदास कविकुलगुरु कालिदास संस्कृत विश्वविद्यालय विद्यन्ते विदुष्याः अपि सन्ति। भवन्तः सर्वसदनस्य उद्घाटनं कृतवन्तः, प्रचलति भगवतः कृपया जगन्नाथस्य कृपया अधिवेशनमपि सफलं भवतु, सार्थकं भवतु। कृते बारं बारं स्वागतम् अभिनन्दनम् अभिवादनम्।
नमो नमः नंदापुरी नमस्कार धन्यवाद महोदय यह भाषण प्रचलतु प्रचलतु अग्रे अग्रे गच्छतु नमस्कार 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 तर्हि अत्र अत्यंत तिरस्कृत धन्यवाद नमस्कार धन्यवाद नमस्कार अत्यंत तिरस्कृत वाच्यध्वनिः तस्य उदाहरणं रामायणात् दत्तं आनन्दवर्धनेन तस्य कारणं अभिनव गुप्तः वदति यत् उक्तं मया इदं न केवलं लक्षणग्रन्थे अपि तु लक्ष्यग्रन्थे अपि ध्वनिः वर्तते एव तादृशम् उदाहरणम् अत्र दत्त्वा इदं आदिकाव्यात् उदाहरणं स्वीकृतम् आनन्दवर्धनेन रविसंक्रांत सौभाग्यस्तुषारावृतमण्डलः निश्वासांध इवादर्शश्चंद्रमान प्रकाशते इति उदाहरणम् अत्र अत्र जहल लक्षण स्वार्थत्यागः अस्याम लक्षणायां भवति कथम् अत्र अत्र विवरणं वर्तते चंद्रस्य परं रवि संक्रांत सौभाग्य सः इदानीं चंद्र न प्रकाशते तस्य स्वरूपं कीदृशं निश्वासांध आदर्श इव तरी अंध शब्द अत्र प्रयुक्त तत्रैव लक्षण हेमंत वर्णने पंचवट्यां रामस्य इयम् उक्तिः अत्र अंधत्व धर्मः आरोपितः परं अंधत्वं कुत्र वर्तते मनुष्ये वर्तते अत्र पदार्थ ग्रहणे असमर्थः अयम् अर्थः अंधत्वं न आदर्शे भवितुम् अर्हति अतएव नेत्रहीनस्य अंधशब्दस्तु नेत्रहीनस्य वाचकः परं अतएव अंधत्वं तत्र न अनुपपन्नम् अतः जहत् स्वार्थ लक्षण अत्र वर्तते लक्षणया तस्य अप्रकाशरूपम् अप्रकाशरूप अर्थः अत्र ग्राह्यः इति लक्षणया अत्यंत तिरस्कृतः वाच्यार्थः इति कृत्वा अत्यंत तिरस्कृत वाच्यध्वनेः उदाहरणम् इदम् इतः परं तेन संलक्षक्रमद्योतित ध्वनिप्रकाराः उक्ताः तर्हि असंलक्षक्रम संलक्षक्रम इति विवक्षितवाच्यध्वनेः प्रकारद्वयं प्रथमम् उक्त्वा अनन्तरं तेषां सूदाहरणं विवरणं आनन्दवर्धनेन कृतम् तर्हि असंलक्षक्रमद्योतः क्रमेण द्योतितः परः इति विवक्षिताभिधेयस्य ध्वनिरात्मा द्विधा मतः इति आनन्दवर्धनः वदति अत्र तर्हि कीदृशं संलक्षण असंलक्षणक्रमत्वं संलक्षणक्रमत्वं च संलक्षक्रमत्वं च तर्हि रसादि अर्थः असौलक्षक्रमव्यङ्ग्यध्वनौ अन्तर्भवति तस्य विविधः भेदः अत्र उक्तः रसादिरिति रसादिरर्थः वाच्यार्थेन सहैव भासते इति कृत्वा तत्र असौलक्षक्रमद्योतितत्वम् कथम् यथा विभावानुभावादयः विभावानुभाव अत्र वर्णितः परं तैः झटित्येव अवभासते रसादि अर्थः तत्र क्रमं न पश्यामः क्रमं न लक्ष्यते अत एव सः असंलक्षक्रमद्योतध्वनिः परं कुत्रचित् विभावानुभावैः विभावानुभावानां क्रमः दर्शनीयः तस्य उदाहरणं तत्र दत्तं वर्तते एवं वादिनी देवर्षि तस्य विवरणं वयम् अग्रे पश्यामः तर्हि रसादिरर्थः वाच्यार्थेन सहैव अवभासते इति तस्य असंलक्षक्रमद्योतितत्वम् रसादि इति किमर्थम् उक्तं तर्हि रसादि इति रसभाव तदाभास तत्प्रशान्तिरक्रमः इति अष्टप्रकारकः ध्वनि अत्र रसादिः शब्देन उक्तः संलक्षक्रमव्यङ्ग्यध्वनौ तस्यापि प्रकारद्वयं तेन प्रोक्तम् आनन्दवर्धनेन प्रकारत्रयम् अर्थशक्त्युद्भवध्वनिः शब्दशक्त्युद्भवध्वनिः उभयशक्त्युद्भवध्वनिः अत्र किञ्चित् भेदः अग्रे मम्मटेन कृतः
आनंदवर्धनेन शब्दशक्त्युद्भवध्वनि अर्थशक्त्युद्भवध्वनि तस्य प्रकारान् अनन्तरम् उक्त्वा सोदाहरणं प्रकारः उक्तः आनन्दवर्धनेन तस्य विवरणं किञ्चित् पश्यामः. वस्तुध्वनि अलङ्कारध्वनि रसध्वनि. रसध्वनिस्तु असमलक्षक्रमव्यङ्ग व्यङ्ग्यध्वनौ भवति, परं वस्तुत्युद्भव ध्वनौ वयं पश्यामः. तस्य उदाहरणानि अपि बहूनि दत्तानि, सर्वेषाम् उदाहरणानां विवरणम् अत्र कर्तुं न शक्यते, परं कानिचन उदाहरणानि अत्र वयं पश्यामः. अर्थशक्त्युद्भवध्वनेः पुनः प्रकारद्वयं तेन उक्तं, प्रौढिमात्रं स्वतः सम्भवी च. प्रौढिमात्र निष्पन्न शरीर इति शब्दप्रयोगः तत्र कृतः तेन. किं तस्य अर्थः? तर्हि यत्र केवलं कविकल्पना वर्तते, कविकल्पनया एव एतादृशः अर्थः यदि द्रष्टव्यः तर्हि तत्र प्रौढिमात्र निष्पन्न शरीर इति भेदः तेन तत्र उक्तः. यथा तत्र एकम् उदाहरणं वर्तते, तस्मिन् उदाहरणे वर्णनं कृतं वर्तते, दिग्गजैः राज्ञः शुभ्रकीर्तिं श्रुत्वा विसतन्तु संहरणाय कृतं क्षुण्णाचालनं यथा वर्तते. एषा तु कविकल्पना एव, यत् बहिः न दृश्यते, निसर्गे यत् न दृश्यते, केवलं कल्पनया एव वयं तत् स्वीकुर्मः, तादृशार्थः यत्र भवति तत्र प्रौढिमात्र निष्पन्न शरीरः. अन्यच्च स्वतः सम्भवी, स्वतः सम्भवी तस्य विवरणम् अत्र कृतम्. औचित्येन बहिरपि सम्भाव्यमानसद्भावः यत्र वर्तते तत्र स्वतः सम्भवी नाम यथावत् वर्णनं यत्र कृतं तत्र यथा वाक्यार्थे आकांक्षा योग्यता सन्निधिं वयं पश्यामः, यत्र योग्यता न वर्तते तत्र लक्षणादिकं भवति, परम् अत्रापि प्रौढिमात्र निष्पन्न शरीरे अपि योग्यता न भवति. अत एव तादृशं वर्णनं केवलं कविकल्पनया क्रियते तत्र प्रौढिमात्र. तस्य प्रकारद्वयम् अनन्तरं मम्मटेन कृतं, तत् अनन्तरं पश्यामः. परं स्वतः सम्भवी ध्वनेः उदाहरणं कुमारसम्भवात् अत्र आनन्दवर्धनेन दत्तम्. एवं वादिनी देवर्षौ, एवं वादिनी देवर्षौ पार्श्वे पितुरधोमुखी लीला कमलपत्राणि गणयामास पार्वती. किमर्थम् अत्र समलक्षक्रम ध्वनिः? तर्हि वाच्यार्थेन सह यत्र रसादीनाम् अवभासनं भवति तत्र साक्षात् रसध्वनिः, परं तत्र यदि किञ्चित् व्यवधानं वर्तते तर्हि व्यवधानेन यदि अर्थाग्राह्यः अनन्तरं तत्र अत्रापि शृङ्गारध्वनि शृङ्गाररसध्वनिरेव, परं प्रथमं तत्र एतद् ज्ञातव्यं पितुः अधोमुखी सा पार्वती तिष्ठा सा तस्याः लीलाकमलपत्राणि गणनं लीलापत्रगणनकार्यं तत्र प्रथमं तया व्यज्यते. लज्जा, तस्याः लज्जा प्रथमं व्यज्यते तत्र. अनन्तरं तस्य पार्वत्याः सम्मतिर् विवाहार्थं तया सम्मतिर्दत्ता इति तदनन्तरं वयं जानीमः व्यङ्ग्यार्थेन इति. अत्र वस्तुध्वनिः, स्वतः सम्भवी ध्वनिः, अनन्तरं संलक्षक्रमव्यङ्ग्यध्वनिः इति अत्र स्पष्टं भवति. अनन्तरम् अलङ्कारध्वनेः उदाहरणानि अपि बहूनि तत्र दत्तानि. रूपकादि अलङ्कारः यदि साक्षात् वर्तन्ते नाम स्फुटरूपेण अलङ्कारः वर्तन्ते चेत् तत्र वाच्यार्थेन ग्राह्याः, परं यदि अलङ्कारः अलङ्काराणां व्यञ्जनं भवति तत्र अलङ्कारध्वनिरपि भवति इति तेन प्रकारः तत्र उक्तः. तेषां भेदः, तेषाम् उदाहरणानि दत्तानि तत्र. ध्वनिकाव्यस्य प्रकारत्रयं ध्वनिकाव्यं, गुणीभूतकाव्यं, चित्रकाव्यम् इति प्रकारत्रयम् आनन्दवर्धनेन कृतम्. तस्य नामानि एतानि, परम् अनन्तरं मम्मटेन तत्र उत्तमकाव्यं, मध्यमकाव्यम्, अधमकाव्यम् इति उक्तम्. अनन्तरं जगन्नाथपण्डितेनापि उत्तमोत्तमकाव्यम्, उत्तमकाव्यं,
मध्यम काव्यम अधम काव्यम इति प्रकारः कृतः तस्य स्वरूपं वयं पश्यामः अनन्तरम् अत्र प्रथम उद्योतद्वये ध्वनि प्रतिष्ठापन अनन्तरं ध्वनिभेदानां विवरणम् अत्र कृतं तृतीय उद्योते चतुर्थ उद्योते च तृतीय उद्योते अपि रसध्वनेः असमलक्षक्रम व्यंग्यध्वनेः अन्य प्रकाराः यथा पदव्यंग्यध्वनि वाक्यव्यंग्यध्वनि प्रबन्धगतध्वनि एतेषां स्पष्टीकरणं तृतीय उद्योते आनन्दवर्धनेन कृतं वर्तते चतुर्थ उद्योते च गुणीभूतव्यंग्यम् तत्र एतादृश विवरणं आनन्दवर्धनेन चतुर्थ उद्योते कृतं वर्तते गुणीभूतव्यंग्यस्य स्वरूपं तत्र प्रोक्तम् एकः श्लोकः तत्र रसकृते रसादि अर्थः कथं यज्यते इत्यस्य कृते एकः श्लोकः प्रदत्तः वर्तते ण्यक्कारो ह्ययमेव तृतीय उद्योते वर्तते अयं श्लोकः अत्र कथं सुप्तिङ्गन्तं पदं वा निपातो वा समासः वा कृत्तद्धितः वा व्यञ्जयन्ति अभिव्यञ्जकाः भवन्ति इत्यस्य उदाहरणम् अत्र दत्तं वर्तते तस्य कृते एकः एव श्लोकः पर्याप्तः सर्वेषां प्रकाराणां कृते इति कृत्वा दत्तः अत्र ण्यक्कारो ययमेव मे यदरयस्तत्राप्यसौ तापसः सोऽप्यत्रैव निहन्ति राक्षसकुलं जीवत्यहो रावणः दिक्दिक्षक्रजितं प्रबोधितवता किंकुम्भकर्णेन वा स्वर्गग्रामटिका विलुण्ठन वृथोच्छूनै किमेभिर्भुजैः अत्र रौद्ररसः रौद्ररसस्य वर्णनम् अत्र वर्तते परम् अस्मिन् श्लोके कृत्प्रत्ययेन तद्धितेन अनन्तरं सुप्पदेन तिङन्तं पदेन ध्वनिः व्यञ्जितः अर्थान्तरसङ्क्रमितध्वनेः प्रकारः अयम् यथा अत्र ण्यक्कारो ह्ययम् अस्मिन् श्लोके रावणस्य अयं श्लोकः रावणः रामस्य वर्णनम् अत्र करोति तस्य क्रोधः रामस्य आक्रमणेन तस्य क्रोधः वर्धते तस्य विवरणम् अस्मिन् श्लोके कृतम् यथा अस्माभिः स्निग्धश्यामल तत्र रामशब्दः रामोऽस्मि सर्वं सहे यथा तत्र दृष्टं रामशब्देन अर्थान्तरसङ्क्रमितध्वनिः तत्र भवति तथैव अस्मिन् श्लोके रावणशब्देन जीवत्यहो रावणः रावणः अत्रापि केवलं रावणः नाम लङ्काधिपति रावणः इति अर्थः न ग्राह्यः तेन सह तेन यानि पराक्रमकृत्यानि कृतानि तानि अपि अत्र अपेक्षितानि तादृशः रावणः अत्र राक्षसकुलं तस्य निहन्ति केन अत्र तापसः निहन्ति तथापि राक्षसः रावणः अत्र जीवति इति अर्थः अर्थान्तरसङ्क्रमितध्वनेः अनन्तरं जीवति इति पदेन किमेभिर्भुजैः एभिः भुजैः किम् एतैः पदैः सर्वत्र व्यञ्जना वर्तते ध्वनिर्वर्तते एतैः सर्वैः रौद्ररसः व्यञ्जितः इत्येतदर्थम् अयं श्लोकः अत्र दत्तः चतुर्थ उद्योगे उद्योते गुणीभूतव्यङ्ग्यस्य स्पष्टीकरणम् आनन्दवर्धनेन कृतं गुणीभूतव्यङ्ग्यस्य प्रकाराः अपि तत्र वर्णितः तेन तस्य चित्रकाव्यविषये एकं वैशिष्ट्यं वर्तते अत्र तेन द्विविधम् इति उक्तं चित्रकाव्यम् तृतीयः प्रकारः नाम ध्वनिकाव्यं गुणीभूतकाव्यम् अनन्तरं चित्रकाव्यं तर्हि चित्रकाव्यविषये तेन काव्यमिति प्रयोगः तत्र शब्दस्य प्रयोगः तत्र न कृतः चित्रमित्येव तर्हि किमर्थं चित्रमित्येव उक्तं तर्हि तस्य वाच्यचित्रं शब्दचित्रम् अपेक्षितं तत्र परं कुत्रचित् यदि केवलं शब्दचित्रमेव भवेत् तर्हि तत् काव्यं भवति वा न वा इति केन तत्र आक्षेपः कस्यचित् आक्षेपः तत्र तस्यापि उत्तरम् आनन्दवर्धनेन अत्र दत्तं चित्रमिति वैचित्र्यं
वैचित्र्यम कीदृशं वैचित्र्यम शब्द वैचित्र्यम वा अर्थ वैचित्र्यम वा तस्य उदाहरणानि दत्तानि तस्य लक्षणमपि अत्र दत्तं वर्तते तेन चित्रकाव्यस्य प्रधान गुणभावाभ्यां व्यंग्यस्यैव व्यवस्थिते काव्ये उभे ततोऽन्यत् तत् चित्रम् अभिधीयते। प्रधान गुणभावाभ्यां व्यंग्यस्य नाम यत्र प्रधान व्यंग्यभावः तत्र ध्वनिकाव्यं गुणभावः यत्र तत्र गुणीभूत व्यंग्यं तदितरं यत्र वर्तते तत् चित्रकाव्यं काव्ये उभे ततोऽन्यत् विधं व्यवस्थितम् इत्यपि उक्तं शब्दचित्रं वाच्यचित्रं च। तर्हि तस्य स्पष्टीकरणम् अत्र आनन्दवर्धनेन दत्तं। चित्रं नाम यत्र न प्रतीयमानार्थ संस्पर्शः यत्र प्रतीयमानार्थः न तर्हि किमर्थं तत् काव्यमपि वक्तुं शक्यते वा न वा इति केनचित् उक्तं। तर्हि सः वदति शब्दवैचित्र्यम् अर्थवैचित्र्यं यत्र भवति तत्र काव्यं भवत्येव परं यदि रसादिपरकता तत्र न स्यात् यदि कवेः तादृश विवक्षा न स्यात् तथापि यदि तत्र शब्दचित्रं वा अर्थचित्रम् आगच्छति चेत् शब्दचित्रं प्रायेण शब्दचित्रं तत्र यमकादि निबन्धनं तेन यदुक्तं तद् यदि वर्तते रसापेक्षया कवेः यदि विवक्षा वर्तते रसपरिपोषस्य तथापि तेन यदि बन्धनादिकं काव्यं तत्र यमकादि अलङ्काराणां युक्तं काव्यं यदि रचितं तर्हि तत् काव्यं भवितुं नार्हति यतोहि यमकादि अलङ्काराणां यत्र वर्णनं क्रियते तत्र रसस्य प्राधान्यं न भवत्येव तादृशं काव्यं न अपेक्षितं। परं यदि तस्य विवक्षा न स्यात् तर्हि तत् काव्यं अत्र भवितुम् अर्हति इति स्पष्टीकरणम् आनन्दवर्धनेन तत्र दत्तम्। तर्हि त्रिप्रकारकं भेदत्रयम् अत्र आनन्दवर्धनेन ध्वन्यालोके उक्तं ध्वनिकाव्यं गुणीभूतव्यङ्ग्यं चित्रकाव्यं च। आनन्दवर्धनात् अनन्तरं मम्मटस्य अवदानं महत्वपूर्णं यतोहि तत्र पुनरीक्षणं तेन कृत्वा मम्मटेन तस्य प्रतिष्ठापना पुनः एकवारं कृता ध्वनेः प्रतिष्ठापना मम्मटेन पुनः एकवारं कृता अत एव तस्य अवदानं महत्वपूर्णम्। अत्र तेन किं कृतं काव्यभेदः तु तादृशः एव परं तेन तस्य नामानि यथा उत्तमकाव्यं मध्यमकाव्यम् अधमकाव्यम् इति उक्त्वा तेषां लक्षणानि तेन दत्तानि। तर्हि कीदृशम् उत्तमकाव्यम् इदम् उत्तमम् अतिशयिनी व्यङ्ग्ये वाच्या ध्वनिर्बुधैः इति कथितः। अतिशयिनी व्यङ्ग्ये वाच्यात् अतिशयिनी व्यङ्ग्ये तत्र आनन्दवर्धनेन शब्दार्थयोः उपसर्जनीकरणम् उपसर्जनी भवनं तत्र उक्तम् आनन्दवर्धनेन एतेन उक्तम् अतिशयिनी वाच्यार्थात् वाच्यात् यत्र अतिशयी व्यङ्ग्यः तत्र ध्वनिः इति भवति। बुधैः इति शब्दस्य तत्र वैयाकरणैः अत्र मम्मटेन वैयाकरणैः वैयाकरणः तु वैयाकरणैः ध्वनितत्वं स्पष्टीकृतमेव परम् अत्र काव्यरसज्ञाः अपि महत्वपूर्णः अत एव सरुदयः यथा अभिनवगुप्तेन उक्तं तादृशः सरुदयः अपि अपेक्षितः अत्र। तस्य उदाहरणं दत्तं वर्तते निःशेषच्युतचन्दनस्तनतटं तत्र उत्तमकाव्यस्य लक्षणम् इति मम्मटेन तद्दत्तं। तत्र सन्ति कैश्चित् कुत्रचित् विप्रतिपत्तयः सन्ति तत्र परं मिथ्यावादिनिदूतिबान्धवजनस्य ज्ञातपीडागमे वापिं स्नातुमितो गतासीन पुनस्तस्याधमस्यान्तिकम् अत्र उत्तम अत्र व्यज्यते इति विवृणोति तस्याः दूत्याः वर्तते तस्य व्यङ्ग्यार्थः का एव तत्र
उत्तमत्वं उत्तम काव्यत्वं ध्वनि काव्यत्वं ध्वनि काव्यम् इति तु न उक्तं परम् उत्तम काव्यत्वं तत्र कथं वर्तते इति तत्र स्पष्टीकृतम्। मध्यमकाव्यं नाम गुणीभूतव्यङ्ग्यं गुणीभूतस्य प्रकारः अपि अन्यत्र तेन उक्ताः परं प्रथमोल्लासे केवलं तस्य लक्षणं दत्त्वा एकम् उदाहरणं मध्यमकाव्यस्य दत्तम्। अतादृशी व्यङ्ग्ये तु मध्यमम् अतादृशी नाम यथा उत्तमकाव्ये ध्वनिकाव्ये यथा वाच्यार्थः व्यङ्ग्यात् अत्र मलिना मुखच्छाया इति उक्त्वा वाच्यार्थस्य चमत्कारिता अत्र वर्धिता तेन वाच्यात् अतिशयिनी व्यङ्ग्यार्थः अत्र न भवति इति कृत्वा मध्यमत्वं वा गुणीभूतत्वम् अत्र वर्तते। गुणीभूतव्यङ्ग्यस्य अन्ये प्रकाराः तेन पञ्चमोल्लासे काव्यप्रकाशस्य पञ्चम उल्लासे अष्ट प्रकारः गुणीभूतव्यङ्ग्यस्य दत्तः यथा रसभाव तदाभास एतेषां सर्वेषां गौणत्वं भवितुम् अर्हति काव्ये। यत्र तेषां गौणत्वं भवति तत्र तस्य गुणीभूतत्वं भवेत् इति प्रकारः अपि अत्र उक्तः तेषाम् उदाहरणं तर्हि तत्र व्यङ्ग्यार्थस्य किञ्चित् गौणता तत्र आगच्छति इति कृत्वा तत्र गुणीभूतव्यङ्ग्यं भवति। अगूढम् अपरस्याङ्गम् अगूढं गूढत्वम् अपेक्षितं ध्वनिकाव्ये व्यङ्ग्यार्थस्य गूढत्वम् अपेक्षितं यदि तद् गूढत्वं तत्र न स्यात् नाम साक्षात् वाच्यार्थेन तस्य ग्रहणं भवति चेत् अगूढव्यङ्ग्यं गुणीभूतं भवति। परं ध्वनिकाव्यस्यैव प्रकारः अत एव ध्वनिकाव्यस्य प्रकारः भवितुम् अर्हति परं व्यङ्ग्यार्थः न तादृशः न गूढः इति कृत्वा तत् गुणीभूतव्यङ्ग्यं भवति। कुत्रचित् अपरस्य अङ्गं ध्वनितत्वं तत्र अपरस्य अङ्गं भवति तत्रापि गुणीभूतत्वं वर्तते। कुत्रचित् वाच्यार्थस्य सिद्धये व्यङ्ग्यार्थस्य वर्णनं कृतं भवति व्यङ्ग्यार्थः तत्र भवति। कुत्रचित् अस्फुटमेव न ज्ञायते तत्र कीदृशः अर्थः एतादृश परिस्थितौ व्यङ्ग्यार्थस्य प्राधान्यं न रक्षति अत एव तत्र गुणीभूतत्वं वर्तते। एतादृश अष्टप्रकारकः गुणीभूतव्यङ्ग्यः अत्र आनन्द मम्मटेन वर्णितः तेषाम् उदाहरणानि अपि दत्तानि यथा रसभाव यदि तेषां नामानि अपि दत्तानि यदि रसस्य गौणता भवति चेत् तत्र रसवदलङ्कारः इति रसभाव एतेषां सर्वेषां गौणत्वं भवितुम् अर्हति यत्र तादृशं वर्णनं कृतं तत्र गुणीभूतत्वम् अस्ति एव। अवरकाव्यम् अत्रापि मम्मटे चित्रनाम्ना कृतं तथा अत्र मम्मटेन न कृतं सः अवरकाव्यं यतोहि तेन प्रकाराः यथा अत्र वर्णितः तर्हि उत्तमत्वं यत्र वर्तते नाम ध्वन्याधारितमेव यत्र ध्वनिः वाच्यात् अतिशायिनी तत्र उत्तम यत्र व्यङ्ग्यार्थस्य गौणत्वं तत्र मध्यमत्वं यत्र अस्फुटव्यङ्ग्यं व्यङ्ग्यार्थं नास्ति इति वक्तुं न शक्यते परम् अस्फुटरूपेण यत्र व्यङ्ग्यार्थः तत्र अवरकाव्यम् अवरकाव्यस्य भेदद्वयं शब्दचित्रं वाच्यचित्रं च परं भेदद्वयम् इति मम्मटेन न कृतं तत् अग्रे जगन्नाथपण्डितेन भेदद्वयं कृतम् अत एव तस्य ध्वनिभेदेषु उत्तमोत्तमकाव्यम् उत्तमकाव्यं मध्यमकाव्यं चित्रकाव्यं च एतादृशं भवति। अत्र शब्दचित्रं वाच्यचित्रम् इति तस्य स्वरूपं यत्र शब्दवैचित्र्यं वर्तते तत्र अवरकाव्यमेव परं शब्दैः तत्र यथा यमकादिभिः अनुप्रासादिभिः वर्णनं कृतं चेत् तत्र शब्दचित्रत्वं भवति। वाच्यचित्रं च उत्प्रेक्षादि उपमा उत्प्रेक्षादि अर्थालङ्कारैः यत्र अर्थः व्यज्यते तत्र तादृशार्थाः
वाच्यचित्रेण अत्र ग्राह्यः अतएव तत्र अवरम स्मृतम इति तेन उक्तम अव्यंग्यम इति अस्फुट अव्यंग्यम अव्यंग्यम लक्षणे तु अव्यंग्यम उक्तमेव परम अव्यंग्यम नाम शब्दचित्रम वाच्यचित्रम अव्यंग्यम अवरम स्मृतम परम अव्यंग्य शब्दस्य अत्र अर्थः अस्फुट अव्यंग्यम इति करणीयः इति कृत्वा तेन एते भेदाः उक्ताः एते केवलं प्रधान रूपेण भेद प्रकारः विवृतः अग्रे चतुर्थ उल्लासे भेद ध्वनि भेदाः यत्र उक्ताः तत्र तेन शरेषु युगकेन्दवः इति यद् प्रमोदचन्द्र महोदयेन उक्तं तथैव तत्र गणना कृता मम्मटेन तर्हि कति ध्वनि भेदाः तत्र शर नाम पञ्च शरेषु पञ्च पञ्च युग शब्देन चत्वारः अर्थः चतुरः इति अर्थः ग्राह्यः ख इति खग इन्दवः एतादृशं विवरणं तेन कृतं तर्हि एतान् सर्वान् भेदान् तेषाम् उदाहरणानि च अत्र तेषां विवरणम् अत्र कर्तुं किञ्चित् कष्टकरं यतोहि समयः धावति परं दीर्घविवरणं मम्मटेन कृतम् अत्र ध्वनिभेदानां सोदाहरणं विवरणं चतुर्थ उल्लासे पञ्चम उल्लासे च कृतं वर्तते मम्मटेन तदनन्तरं जगन्नाथपण्डितेन ये प्रकाराः कृताः तस्याः विवरणं किञ्चित् करणीयं चतुर्विधत्वम् उक्तं काव्यस्य चतुर्विधत्वं तेन उक्तं जगन्नाथपण्डितेन तत्र ध्वनिभेदाः एते एव केवलं चतुर्विधः कीदृशः चतुर्विधत्वं तत्र काव्यस्य तर्हि उत्तमोत्तम काव्यं नाम यत् आनन्दवर्धनेन ध्वनिकाव्यरूपेण उक्तं तदेव अत्र ध्वनिकाव्यम् उत्तमोत्तम काव्यं तस्य लक्षणं यद् जगन्नाथपण्डितेन दत्तं तत्रापि वयं साधर्म्यं द्रष्टुं शक्नुमः यथा आनन्दवर्धनेन कृतं तथैव अत्रापि शब्दार्थौ यत्र गुणीभावितात्मानौ कमप्यर्थम् अभिव्यङ्क्तः तद् आद्यं तर्हि उपसर्जनीयं गुणीभावनं समानं कयोः शब्दार्थयोः शब्दार्थौ यत्र गुणीभावित आत्मानौ यत्र गुणीभवनं भवति तत्र एकः अत्र अन्यः शब्दः प्रयुक्तः कमपि अर्थम् अभिव्यङ्क्तः तर्हि कमपि अर्थमिति तेन किम् अपेक्षितम् अत्र तर्हि तस्य स्पष्टीकरणं सः ददाति कमपि इति चमत्कृति भूमिः चमत्कारः चमत्काररूप अर्थः तत्र भवितुम् अर्हति किमर्थम् अयं शब्दस्य अस्य शब्दस्य प्रयोगः जगन्नाथपण्डितेन कृतः तर्हि तत्र जगन्नाथपण्डितः वदति अतिगूढ स्फुटव्यङ्ग्ययोः निरासः अत्र कर्तव्यः इति कृत्वा कमपि अर्थम् अभिव्यङ्क्तः तत् उत्तमोत्तमकाव्यं ध्वनिकाव्यम् इति तत्र नववधुवर्णनं कृतं तेन एकस्मिन् श्लोके उत्तमोत्तमकाव्यस्य उदाहरणरूपेण अनन्तरम् उत्तमकाव्यम् एतद् उत्तमकाव्यं न मम्मटस्य उत्तमकाव्यस्वरूपम् अस्य लक्षणम् अत्र जगन्नाथपण्डितेन दत्तं यत्र व्यङ्ग्यम् अप्रधानमेव सच्च चमत्कारकारणं चमत्कारशब्दस्य प्रयोगः अत्रापि कृतः उत्तमकाव्ये कस्य निवारणं करणीयं गूढव्यङ्ग्यस्य स्फुटव्यङ्ग्यस्य च निरासः तत्र करणीयः इति कृत्वा चमत्कारशब्दस्य प्रयोगः उत्तमोत्तमकाव्यस्य लक्षणे कृतः अत्र उत्तमकाव्ये नाम गुणीभूतकाव्ये गुणीभूतव्यङ्ग्ये व्यङ्ग्यम् अप्रधानं व्यङ्ग्य तादृशमेव लक्षणं तादृशमेव शब्दः किञ्चित् भिन्नः व्यङ्ग्यार्थस्य अप्राधान्यम् अत्रापि उक्तं तत्रापि चमत्कारकारणं तद् द्वितीयम् अत्र चमत्कारः कीदृशः कस्य निवारणम् अस्मिन् लक्षणे तेन करणीयं तर्हि सः वदति वाच्यचित्राति प्रसङ्गवारणाय नाम गुणीभूतव्यङ्ग्ये वाच्यचित्रस्य अन्तर्भावः
न भवतु इति कारणेन अत्र चमत्कार शब्दस्य प्रयोगः अत्र कृतः. जगन्नाथ पण्डितस्य उत्तम काव्यं नाम गुणीभूत व्यंग्यम्. मध्यम काव्यं वाच्यचित्रं, ये प्रकारद्वयं यथा उक्तं, प्रकारद्वयम् अपि न, मम्मटेन केवलं अवर काव्यम् इति उक्तं. अवर काव्यं शब्दचित्रं वाच्यचित्रं, तस्य जगन्नाथ पण्डितेन प्रकारद्वय रूपेण तस्य स्पष्टीकरणं, तस्य विवरणं कृतं. तर्हि जगन्नाथ पण्डितस्य मध्यम काव्यं नाम वाच्य चमत्कृतिर् यत्र भवति तत्र मध्यम काव्यं, तस्य लक्षणं सः ददाति अत्र. यत्र व्यंग्य चमत्कार समानाधिकरणे वाच्यम अचमत्कार, वाच्यम चमत्कार तृतीयम्. यत्र वाच्य चमत्कृतिर् केवलं वाच्य वैचित्र्यं यत्र भवति तादृशः प्रकारः मध्यम काव्यम् इति विवरणं तेन कृतं. तस्य उदाहरणमपि दत्तं. चतुर्थः प्रकारः अधम काव्यम्. तर्हि अधम काव्यम् यत्र यत्रार्थ चमत्कृत्युपस्कृता शब्द चमत्कृतिः, अत्र शब्द चमत्कृतिरेव प्रायेण दृश्यते, अत एव तद् अधमम् अवरम् अवर काव्ये, मम्मटस्य अवर काव्ये शब्दचित्रं वाच्यचित्रं च एकस्मिन्नेव प्रकारे विवृतं मम्मटेन, परम् अत्र तेन प्रकारद्वयं कृतं जगन्नाथ पण्डितेन. अत एव मध्यम काव्यं वाच्यचित्रम्, अधम काव्यं च शब्दचित्रम्. शब्दचित्रस्य कृते केवलम् अनुप्रासादि अलङ्काराणां यत्र विवरणं क्रियते तत्र श्लोकः दत्तः वर्तते. मित्रात्रिपुत्रनेत्राय एतादृश शब्दरचना तत्र भवति, केवलम् अनुप्रासादिकं तत्र न काव्यत्वम्. अत एव तत्र अधम काव्यरूपेण तस्य वर्णनं तेन कृतम्. एतत्तु तेन कृतमेव, परं मम्मटसम्मतं त्रिप्रकारकं काव्यं यद्वर्तते तस्यापि निराकरणं जगन्नाथपण्डितेन अत्र कृतं. तस्य मतम् अत्र वर्तते. वाच्यचित्रं तु किञ्चित् सरसं, सरसम् इति रसेन सहितम् इति न, उत्तमं शब्दचित्रात् शब्द तत्र भेदः वयं द्रष्टुं शक्नुमः. भेदः अत एव तस्य प्रकारद्वयं करणीयं, न तत्र यथा मम्मटेन कृतं तथा अवरकाव्ये तस्य अन्तर्भावः न करणीयः, तस्य भिन्नत्वं प्रतिपादनीयम् इति. तस्य अर्थचित्रे अधिकचमत्कारस्य, तत्र अधिकचमत्कारः अर्थचित्रे, अत एव तत् किञ्चित् उत्तमतरम् इति वक्तुं शक्यते अवरकाव्यात्. शब्दचित्रे तु न्यूनचमत्कारस्य विवरणं वर्णनं वर्तते, अतः तस्य उभयोः साम्यं वक्तुम् अयुक्तम् इति तस्य आशयः. तरतमभावः अत्र अस्ति एव, अतः तस्य विवरणं तेन मध्यमकाव्यम् अधमकाव्यम् इति कृतम्. एतादृश विवरणं जगन्नाथ पण्डितेन कृतं वर्तते. आनन्दवर्धनात् यद्दृष्टं, ध्वनिभेदाः दृष्टाः, तेषां पूर्णं विवरणं अत्र मया न कृतं समयाभावात्. यतोहि यदि मम्मटस्य मम्मटेन सर्वाधिकप्रकाराः विवृताः, ध्वनिभेदाः विवृताः, तेषां उदाहरणानि, तस्य स्वरूपम्, एतत् सर्वम् अत्र किञ्चित् वक्तुं न शक्यते समयाभावात्. तर्हि तत्र भेदः कथम् आनन्दवर्धनात् प्रभृति जगन्नाथपर्यन्तं कथं तस्य विवरणम् अभवत्, कुत्र साम्य, कुत्र साम्यभेदयोः किञ्चित् विवरणम् अपि मया कृतम्. तर्हि चर्चायां समयो गच्छतु इति अस्माकम् अभिप्रायः. प्रायशः भारतस्य लब्धप्रतिष्ठा अलङ्कारिकाः अत्र सन्ति, आचार्य राधामाधवदास पूर्वतन कुलपतये अपि सन्ति, रघुनाथ पण्डा महोदयाः सन्ति, पूर्णचन्द्र महोदयाः सन्ति अस्माकं राजस्थानतः, भागीरथी नन्द महोदया सन्ति अस्माकं लाल बहादुर संस्कृत विश्वविद्यालयतः,
सत्यनारायण आचार्य वर्या सन्ति तिरुपति तः अन्य सुशांत राज महोदय सन्ति अस्माकं पुरी तः बहवः आचार्य सन्ति अस्तु बहु शोभनं भवद्भिः विख्यातम् वस्तुतः ध्वनितत्वं तु इदानीं यावत् तस्य अन्तःप्रविष्टं वयमपि समर्थाः न एतदर्थं यत् छात्राणाम् उपकाराय अस्माकं प्रत्यभिज्ञानार्थमेव तलस्पर्शी विवरणं किञ्चित् मया कृतम् अस्तु बहु शोभनं इदानीं वयं प्रतिस्पन्दरूपेण श्रोष्यामः आचार्य भागीरथ नन्दवर्याः सन्ति तेषां मुखारविना पञ्चनिमेषात्मकम् एव प्रतिस्पन्दं श्रोष्यामः मुखं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्द माधव परम सम्माननीयः समेपि अस्माकं वरिष्ठाः आचार्याः आचार्य प्रमोद चंद्र मिश्र महोदयः आचार्य राधा माधव दास महोदयः आचार्य रघुनाथ पंडा महोदयः एवं अस्माकं समेषामपि वन्दनीयः कस्माच्चित् कारणात् इदानीं न दृश्यमानाः भवन्ति आचार्य हरेकृष्ण शतपथी महोदयः अपरे आचार्य पूर्णचन्द्र उपाध्याय महोदयः आचार्य गुप्तेश्वर सुरेन्द्र महोदय एवं समेपि आचार्य सुशांत कुमार राज महोदयः आचार्याः नृसिंहनाथ गुरु महोदयः सोमनाथ दास महोदय कम गणयामि कम त्यजामि पुनः अस्माकं समेषा अद्य महान् अयं प्रमोदस्य अवसरः यत् अस्माकं भगिनी अत्यन्तं यथा मया श्रुतं तासां तु तलावगाहि पाण्डित्यं साहित्यशास्त्रमाधृत्य वर्तते अतः ताः हृदयेन अहम् अभिनन्दामि माननीयाः नन्दापुरी महोदयाः अद्य विशेषतः काव्यभेदान् आश्रित्य तत्र च ध्वनिभेदान् आश्रित्य ताभिः अनेकमत्र विमृष्टम् उपस्थापितं च प्रायेण अध्यापनकाले यथा अस्माकं प्रतिवर्षं प्रतिसत्रं च समयः तत्र एतादृशेषु स्थलेषु अनेके विषयाः अस्माभिः उच्छेद्यः भवन्ति के भेदाः तेषां कीदृशाः प्रकाराः इति प्रायेण छात्राः स्वयमेव पठन्ति समयाभावः वयं पाठयितुं न शक्नुमः सामान्यसिद्धान्तान् उक्त्वा यदा अग्रेसरामः तदानीं परीक्षा आयाति अतः छात्राः स्वयमेव पठन्ति कुत्रचित् ते यदि वाञ्छन्ति तर्हि वयं पाठयामः अतः तान् सर्वान् एव विषयान् तत्र करतलीकृत्य अत्र माननीयया नन्दापुरी महोदयया उपस्थापितः इति महते प्रमोदाय सुतराम्नः तत्र वस्तुतः यथा अहं विश्वसिमि यथा मम मतिः काव्यभेदान् वयं गणयितुं न शक्नुमः काव्य नाम तत्र कारणं किम् यथा अस्माभिः दृष्टं यत् ध्वनेः इयं तु भेदाः एतानपि भेदान् अतिरिच्य अपरेपि प्रभूततमाः भेदाः भवन्ति सामान्यतः एते भेदाः तत्र साक्षात् नाट्यशास्त्रकारोऽपि वदति अपरेपि ध्वनिकार काव्यप्रकाशकारादयोऽपि वदन्ति एकस्यैव शृङ्गाररसस्य भेदान् वयं गणयितुं न शक्नुमः तर्हि सर्वस्यापि ध्वनेः नाम सर्वेषां ध्वनिभेदानां का गणना सर्वेषां तत्र कथं गणना कर्तुं शक्यते अस्माभिः
वयं पुनः वयम् एते एते तु भेदस्तले एतादृशः भेदाः अस्माभिरपि तत्र गणनीयाः भवन्ति। अतः अनन्तः भेदाः एकस्यैव संभोगस्य परस्पराधरपानचुम्बनादि भेदात् अनन्त्यं तर्हि का गणना सर्वेषां। तर्हि एवं भूतानां भेदानां संकलनं कृत्वा यदत्र माननीय महोदया महोदयया नन्दापुरीवर्यया अत्र उपस्थापिताः ते भेदाः अत्यन्तम् अस्माकं समेषामपि ग्राह्याः। किन्तु मम अयं कथनस्य अवसरः यत् अत्र वस्तुतः भवन्तः चिन्तयन्तु, सर्वेपि चिन्तयन्तु, एतानि यानि शास्त्राणि एते ये मार्गोपदेशाः ते वस्तुतः प्राचीनाः, अर्थात् येभिः उपदेशैः येभिः सिद्धान्तैः कश्चन नाम कश्चन मार्गः अस्माकं पुरस्तात् अस्माकम् आचार्यैः उपदिष्टः। तत्र अस्माभिः यद् दृश्यते अस्माकं वाक्सरणिः कीदृशी, वयं कीदृशीं वाचं वदामः, वाचि पुनः कदाचित् कदाचित् ध्वनिभेदेष्वपि अनुक्त्वापि किमपि शब्दम् अनुक्त्वापि की अर्थात् शब्देन अर्थम् अप्रकाशयन्नपि वक्ता तत्र व्यङ्ग्यार्थम् उपस्थापयति यथा संकेतादिषु चेष्टा इत्यादिषु। इदानीं तदानीमपि तेषां नाम आचार्याणां काले कालिदासयुगे वाल्मीकिकाले व्यासकाले वेदेषु एतादृशाः सिद्धान्ताः एतादृशाः भेदाः आसन्। इदानीम् अस्माकं कृते इदमेकम् आवाहनं भवति यत् आधुनिक न केवलम् इदं तु संस्कृतभाषाम् आश्रित्य एतादृशाः सिद्धान्ताः उपस्थापिताः सन्ति, प्रत्येकम् ये पारम्परिकाः भेदाः भवन्ति ते इदानीमपि मातृभाषासु अन्यत्र अस्माकं आधुनिकसाहित्ये ते अनुसृताः भवन्ति तत्र तत्र। यथा भवन्तः जानन्ति अस्माकम् एका केतकी नायक महोदय उत्कलभाषया संस्कृतकाव्यतत्त्वविचार इति मैडम पुरी मैडम तत्र तया संस्कृतकाव्यतत्त्वविचार इति उत्कलभाषया लिखितः ग्रन्थः। तत्र एतावत् काव्यभेदाः ये काव्यभेदाः अस्माकं संस्कृतसाहित्ये निर्णीताः ते सर्वेपि भेदाः तेषां सर्वेषां भेदानाम् उत्कलसाहित्ये उदाहरणानि कुत्र कुत्र सम्भाव्यन्ते कुत्र कुत्र भवितुमर्हन्ति सर्वाणि ताभिः प्रदर्शितानि। तेन किं भवति अस्माकं या व्यायतिः संस्कृतसाहित्यस्य या व्यायतिः, अन्यथा जनाः अस्मान् कथयन्ति यत् भवतां सिद्धान्तः भवतां गृहे एव, तेन अस्माकं कः लाभः, अन्येपि भाषाभाषिणः एवं वदेयुः। अतः इदानीम् अस्माकम् अयम् अवसरः इदमपि आवाहनं यत् आधुनिकरीत्या एतेषां भेदानां पुनः अन्वेषणं भवतु, पुनः तत्र तत्र यत्र यथा कश्चन बालः अथवा वयं कोऽपि न किमपि वाक्यं वयं उद्धरामः उद्गिरामश्च तत्र तत्र किं तत्र वस्तुतः वयं जानीमः कश्चन बालः एवम् इङ्गितं करोति एवं सङ्केतं करोति, एषः जनः अनेन शब्देन अस्य प्रतिकूलम् अर्थम् उपस्थापयितुम् वाञ्छति इति सर्वं वयं जानीमः, परन्तु तत्तत् स्थलं
यत्यत् स्थलम् इदानीं सामान्य जनानामपि दूरे वर्तते तत् स्थलम् अस्माभिः येभिः भेदैः उपस्थापनीयं वर्तते इति तेन किं भवति तेन काव्यभेदच्छलेन अस्माकं शब्दप्रयोगस्य सूक्ष्मता ज्ञानाय अस्माकं सामाजिकानामपि बलवत्तरता अवश्यमेव उपतिष्ठेत इति समेषां पुरस्तात् माननीयाभिः आचार्याभिः सन्दर्शितम् उपस्थापितं तत्तु सर्वम् अस्माकम् अनुकरणीयमेव अतः मूर्ध्ना हार्दं धन्यवादं विज्ञाप्य अत्रैव विरमामि विस्तरा धन्यवादः बहु शोभनम् धन्यवादाः आचार्यः भागीरथीनन्दमहोदयः वस्तुतः कितकिनायकमहोदयः यत् कार्यं कृतं तथैव कार्यम् अपेक्षते इदानीमपि सर्वास्वाञ्चलिकभाषासु यत् साहित्यं समृद्धं साहित्यं वर्तते तत्र अस्माकं संस्कृतकाव्यतत्त्वानि कुत्र कुत्र सन्ति कथं सन्ति तस्य आविष्कारं कृत्वा यदि गवेषणं चलिष्यति तर्हि संस्कृतं सार्वकालिकम् इति वयं प्रमाणयितुं समर्थाः नास्त्यत्र सन्देहस्य अवसरः बहु शोभनम् इदानीं कालः समागतः नृसिंहगुरुमहोदयाः सन्ति अहम् अनुरुन्धे गुरुमहोदयानां मुखारविन्दात् धन्यवादात्मिकां वैखरीं वयम् इदानीं शुश्रूष्यामः नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः सभाय नमः महर्षि व्यासदेव राष्ट्रीय पाच्यविद्या गवेषणा केंद्र पक्षतः समायोजितायां साहित्य शास्त्र श्रृंखलायां भवतां सर्वेषां वंदनम अभिनंदनम करोमि अस्माकम् अहोभाग्यं यत् अस्माकम् मुख्यवक्त्री यथा ध्वनितत्व विमर्श विषय प्रतिपादिता तेन वयं सर्वे आनंदिताः अनुगृहीतश्च अत्र निवेदयितुम् इच्छामि सर्वदा मम आदर्शभूताः कण्ठे वाद्यभिः विराजिताः साहित्यशास्त्रे उडुनाथसदृशाः अलङ्कारशिरोमणयः महाकवयः महामहोपाध्यायाः वन्दनीयाः अभिनन्दनीयाः सन्ति आचार्याः हरेकृष्णशतपथीमहोदयाः एतेषां विषये केवलमात्रं वक्तुं शक्यते श्रेष्ठम् अध्यापकं विज्ञं ज्ञानविज्ञानशालिनं कल्याणकारकं नित्यं हरेकृष्णं नमाम्यहं हरेकृष्णं नमाम्यहम् अतः प्रणतिपुरस्सरं कार्तज्ञं कार्तज्ञं विनिवेदयामि किञ्च जास्ति अस्माकं मुख्यवक्त्री आचार्य नन्दापुरी महोदया सा अस्माकं प्रेरणा प्रदाय प्रिय अस्ति यतोहि पाश्चात्य साहित्य संरक्षिका नारीजातेः स्वाभिमान संवर्धिका इयं सम्प्रति कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये संस्कृतं संस्कृतेतर भाषा संकाय प्रमुख रूपेण विराजिता तत्र विराजते अतः प्रणति पुरस्सरं कार्तज्ञं कार्तज्ञं विनिवेदयामि किञ्च धीराः नम्राः सदा शान्ताः सन्ति अस्माकं प्रमोदचन्द्र मिश्र महोदयः किञ्च मम भाग्यनिर्धारकाः आदर्शभूताः आचार्याः सन्ति भागीरथी नन्दमहोदयः प्रोफेसर अस्माकं सत्यनारायण आचार्य महोदयः सुकांत कुमार सेनापति महोदयः सर्वेभ्यः प्रणति पुरस्सरं कार्तज्ञं विनिवेदयामि किञ्च अत्र सन्ति अस्माकं राधामाधव महोदयः दास महोदयः रघुनाथ पंडा महोदयः अपि च सन्ति अत्र वसंत कुमार मिश्र महोदयः सुशांत कुमार राज महोदयः पूर्णचंद्र उपाध्याय महोदयः विश्वनाथ महंत महोदयः एवं च दुर्गाचरण शतपथी महोदयः उमाकांत पंडा महोदयः अग्रजः बुद्धेश्वर सरंगी महोदयः अग्रजः सोमनाथ दास महोदयः सर्वेभ्यः प्रणति पुरस्सरं कार्तज्ञं विनिवेदयन् विरमामि विस्तरात् जयतु भारतं जयतु संस्कृतम् अच्छा तस्मै गुरुमहोदयाय अपि धन्यवाद वाक्यं व्याहराम अस्तु महान् कालः अस्माभिः शास्त्रचर्चयामेव व्यवहृतः आगामिनि भानुवासरे पुनश्च श्रोष्यामः गुणीभूत व्यङ्ग्यभेदाः आचार्यः
धर्मानंद राउत महोदयः दिल्लीस्थः लाल बहादुर शास्त्री केंद्रीय विश्वविद्यालयस्य वरिष्ठः कवयः आलंकारिकः समागमिष्यन्ति। इदानीं शान्तिपाठस्य कालः समागतः। वयं सर्वे इदानीं शान्तिपाठं करिष्यामः। ततः पूर्वम् अस्माकं जे निर्देशकाः सन्ति गुरुकुल संस्कृत महाविद्यालयस्य अध्यक्षः व्यासश्री गवेषणा केंद्रस्य निर्देशकः उमाकांत पण्डा महोदयः संप्रार्थ्यन्ते शान्तिपाठं उपस्थापयन्तु। हरिः ॐ। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति राप शांति औषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। अस्तु सर्वे अनम्यूट कुर्वन्तु। विश्वकल्याणार्थं वयं प्रार्थनां करिष्यामः। सर्वे शांति शांति शांति।